त्रिसप्ततितमः सर्गः इन्द्रजित् मायायुद्धम्। ततो हतान् राक्षसपुङ्गवांस्तान् देवान्तकादित्रिशिरोतिकायान् रक्षोगणास्तत्र हतावशिष्टाः ते रावणाय त्वरितं शशंसुः। ततो हतांस्तान् सहसा निशम्य राजा मुमोहाश्रुपरिप्लुताक्षः पुत्रक्षयं भ्रातृवधं च घोरं विचिन्त्य राजा विपुलं प्रदध्यौ। ततस्तु राजानमुदीक्ष्य दीनं शोकार्णवेशं परिपुप्लुवानं रथर्षभो राक्षसराजसूनुः तमिन्द्रजिद्वाक्यमिदं बभाषे। न तातमोऽहं प्रतिगन्तुमर्हसि यत्रेन्द्रजिज्जीवति राक्षसेन्द्र। मद्बाणनिर्भिन्न विकीर्णदेहाः प्राणैर्वियुक्ताः समरे पतन्ति। नेन्द्रारिबाणाभिहतो हि कश्चित् प्राणान् समर्थः समरेऽभिपातुम्। पश्याध्य रामं सह लक्ष्मणेन मद्बाणनिर्भिन्न विकीर्णदेहं गतायुषं भूमितले शयानं शितैशरैराचित सर्वगात्रम्। इमां प्रतिज्ञां शृणु शक्रशत्रोः सुनिश्चितां पौरुषदैवयुक्ताम्। अद्यैव रामं सह लक्ष्मणेन सन्तर्पयिष्यामि शरैरमोघैः। अध्येन्द्र वैवस्वत विष्णुमित्रः साध्याश्वि वैश्वानरचन्द्रसूर्याः। द्रक्ष्यन्तु मे विक्रममप्रमेयम् विष्णोरिवोग्रं बलियज्ञवाटे। स एव मुक्त्वा त्रिदशेन्द्रशत्रुः आपृच्छ राजानमदीनसत्त्वक। समारुरोहानिलतुल्यवेगं रथं खरश्रेष्ठसमाधियुक्तं तमास्थाय महातेजाः रथं हरिरथोपमं जगाम सहसा तत्र यत्र युद्धमरिन्दमः। तं प्रस्थितं महात्मानम् अनुजग्मुर्महाबलाः संहर्षमाणा बहवः धनुः प्रवरपाणयः। गजस्कन्धगता केचित् केचित् प्रवरवाजिभिः व्याघ्रवृश्चिकमार्जारैः खरोष्ट्रैश्च भुजङ्गमैः वराहैश्वापदै सिंहैः जम्बुकै पर्वतोपमैः शशहंसमयूरैश्च राक्षसा भीमविक्रमाः। प्रासमुद्गरनिस्त्रिंश परश्वधगदाधराः सशङ्खनिनदै पूर्णैः भेरीणां चापि निःस्वनैः। जगाम त्रिदशेन्द्रारिः स्तूयमानो निशाचरैः सशङ्खशशिवर्णेन छत्रेण रिपुसूदनः। रराज प्रतिपूर्णेन नभश्चन्द्रमसा यथा अवीद्यत ततो वीरः हैमैर्हेम विभूषितैः। चारुचामरमुख्यैश्च मुख्यः सर्वधनुष्मतां स तु दृष्ट्वा विनिर्यान्तं बलेन महतावृतं। राक्षसाधिपति श्रीमान् रावणः पुत्रमब्रवीत् त्वमप्रतिरथः पुत्र त्वया वैवासवोजितः। किं पुनर्मानुषं धृष्यं विहनिष्यसि राघवं तथोक्तो राक्षसेन्द्रेण प्रत्यगृह्णान्महाशिषः। ततस्त्विन्द्रजितालङ्का सूर्यप्रतिमतेजसा रराज प्रतिवीरेण द्यौरिवार्केण भास्वता। ससम्प्राप्य महातेजाः युद्धभूमिमरिन्दमः स्थापयामास रक्षांसि रथं प्रति समन्ततः। ततस्तु हुतभोक्तारं हुतभुक्सदृशप्रभः जुहाव राक्षसश्रेष्ठः मन्त्रवद्विधिवत्तदा। सह विर्लाजसंस्कारैः माल्यगन्धपुरस्कृतैः जुहुवे पावकं दीप्तं राक्षसेन्द्रः प्रतापवान्। शस्त्राणि शरपत्राणि समिधोत्थ विभीतकाः लोहितानि च वासांसि स्रुवं काष्णाय संतथा। स तत्राग्निं समास्तीर्य शरपत्रैः सतोमरैः छागस्य कृष्णवर्णस्य गलं जग्राह जीवतः।
सकृदेव समिद्धस्य विधूमस्य महार्चिषः बभूवुस्तानि लिंगानि विजयं यान्यदर्शयन् प्रदक्षिणावर्थशिखः तप्तकाञ्चनभूषणः हविस्तत्प्रतिजग्राह पावकः स्वयमुत्थितः सोऽस्त्रमाहारयामास ब्राह्ममिन्द्ररिपुस्तदा धनुश्चात्मरथं चैव सर्वं तत्राभ्यमन्त्रयत् तस्मिन्नाहूयमाने स्त्रे हूयमाने च पावके सार्कग्रहेन्दुनक्षत्रं वितत्रासनभस्थलं सपावकं पावकदीप्ततेजाः हुत्वा महेन्द्रप्रतिमप्रभावक स चापबाणासिरथाश्वसूतः खेन्तर्धदेत्मानमचिन्त्यरूपः ततो हयरथाकीर्णं पताकाध्वजशोभितं निर्ययौ राक्षसबलं नर्दमानं युयुत्सया तेशरैर्बहुभिः शस्त्रैः तीक्ष्णवेगैरलङ्कृतैः तोमरैरङ्कुशैश्चापि वानराञ्जघ्नुराहवे रावणिस्तु ततः क्रुद्धः तान्निरीक्ष्य निशाचरान् हृष्टा भवन्तो युध्यन्तु वानराणां जिघांसया ततस्ते राक्षसाः सर्वे नर्दन्तो जयकाङ्क्षिणः अभ्यवर्षंस्ततो घोरान् वानरान् शरवृष्टिभिः स तु नालीकनाराजैः गदाभिर्मुसलैरपि रक्षोभिः संवृतः सङ्ख्ये वानरान् विचकर्तः ते वध्यमानाः समरे वानरापादपायुधाः अभ्यध्रवन्तसहिताः रावणीं रणकर्कशम् इन्द्रजित्तु ततः क्रुद्धः महातेजा महाबलः वानराणां शरीराणि व्यधमद्रावणात्मजः शरेणैकेन च हरीन् नव पञ्च च सप्त च चिच्छेद समरे क्रुद्धः राक्षसान् सम्प्रहर्षयन् सशरैः सूर्यसङ्काशैः शातकुम्भविभूषितैः वानरान् समरे वीरः प्रममाथ सुदुर्जयः ते भिन्नगात्रा समरे वानराशरपीडिताः पेतुर्मथितसङ्कल्पाः सुरैरिव महासुराः तं तपन्तमिवादित्यं घोरैर्बाणगभस्तिभिः अभ्यधावन्तसंक्रुद्धाः संयुगे वानरर्षभाः ततस्तु वानराः सर्वे भिन्नदेहा विचेतसः व्यथिता विद्रवन्ति स्म रुधिरेण समुक्षिताः रामस्यार्थे पराक्रम्य वानरास्त्यक्तजीविताः नर्दन्तस्तेऽभिवृत्तास्तु समरे सशिलायुधाः ते द्रुमैः पर्वताग्रैश्च शिलाभिश्च प्लवङ्गमाः अभ्यवर्षन्त समरे रावणीं पर्यवस्थिताः तद्रुमाणां शिलानां च वर्षं प्राणहरं महत् व्यपोहत महातेजाः रावणिः समितिञ्जयः ततः पावकसङ्काशैः शरैराशिविशोपमैः वानराणामनीकानि बिभेदसमरे प्रभुः अष्टादशशरैस्तीक्ष्णैः सविद्ध्वा गन्धमादनं विव्याधनवभिश्चैव नलं दूरादवस्थितम् सप्तभिस्तु महावीर्यः मैन्दं मर्मविदारणैः पञ्चभिर्विशिखैश्चैव गजं विव्याधसंयुगे जाम्बवन्तं तु दशभिः नीलं त्रिंशद्भिरेव च सुग्रीवमृषभं चैव सोऽङ्गदं द्विविधं तथा घोरैर्दत्तवरैस्तीक्ष्णैः निष्प्राणानकरोत्तदा अन्यानपि तथा मुख्यान् वानरान् बहुभिः शरैः अर्दयामास संक्रुद्धः कालाग्निरिव मूर्छितः सशरैः सूर्यसङ्काशैः सुमुक्तैः शीघ्रगामिभिः वानराणामनीकानि निर्ममन्थ महारणे आकुलां वानरीं सेनां शरजालेन मोहिताम्
हृष्टस्य परया प्रीत्या ददर्श क्षतजोक्षिताम् पुनरेव महातेजाः राक्षसेन्द्रात्मजो बली संसृज्य बाणवर्षं च शस्त्रवर्षं च दारुणं ममर्दवानरानीकम् इन्द्रजित्त्वरितो बली स्वसैन्यमुत्सृज्य समेत्य तूर्णं महारणे वानरवाहिनीषु अदृश्यमानशरजालमुग्रं ववर्ष नीलाम्बुधरो यथाम्बु ते शक्रजिद्बाणविशीर्णदेहाः मायाहता विस्वरमुन्नदन्तक रणे निपेतुर्हरयोद्रिकल्पाः यथेन्द्रवज्राभिहता नगेन्द्राः ते केवलं संददृशुषिताग्रान् बाणान् रणे वानरवाहिनीषु मायानिगूढं तु सुरेन्द्रशत्रुं न चावृतं राक्षसमभ्यपश्यन् ततः स रक्षोऽधिपतिर्महात्मा सर्वादिशो बाणगणैषिताग्रैः प्रच्छादयामास रविप्रकाशैः विषादयामास च वानरेन्द्रान् सशूलनिस्त्रिंशपरश्वधानि व्याविध्यदीप्तानलसन्निभानि सुविस्फुलिङ्गोज्ज्वलपावकानि ववर्ष तीव्रं प्लवगेन्द्रसैन्ये ततोज्ज्वलनसङ्काशैः शितैर्वानरयूथपाः ताडिता शक्रजिद्बाणैः प्रफुल्ला इव किं शुकाः तेऽन्योन्यमभिसर्पन्तक निनदन्तश्च विस्वरं राक्षसेन्द्रास्त्रनिर्भिन्नाः निपेतुर्वानरर्षभाः उदीक्षमाणा गगनं केचित् नेत्रेषु ताडिताः शरैर्विविशुरन्योन्यं पेतुश्च जगतीतले हनुमन्तं च सुग्रीवम् अङ्गदं गन्धमादनं जाम्बवन्तं सुषेणं च वेगदर्शिनमेव च मैन्दं च द्विविधं नीलं गवाक्षं गजगोमुखौ केसरीं हरिलोमानं विद्युद्दंष्ट्रं च वानरं सूर्याननं ज्योतिमुखं तथा दधिमुखं हरिं पावकाक्षं नलं चैव कुमुदं चैव वानरं प्रासैशूलैषितैर्बाणैः इन्द्रजित्मन्त्रसंहितैः विव्याधहरिशार्दूलान् सर्वांस्तान् राक्षसोत्तमः स वै गदाभिर्हरियूथमुख्यान् निर्भिद्य बाणैस्तपनीयपुङ्खैः ववर्ष रामं शरवृष्टिजालैः स लक्ष्मणं भास्कररश्मिकल्पैः स बाणवर्षैरभिवर्ष्यमाणः धारानिपातानिवतानचिन्त्य समीक्षमाणः परमाद्भुतश्रीः रामस्तदा लक्ष्मणमित्युवाच असौ पुनर्लक्ष्मणराक्षसेन्द्रः ब्रह्मास्त्रमाश्रित्य सुरेन्द्रशत्रुः निपातयित्वा हरिसैन्यमुग्रम् अस्मान् शरैरर्धयति प्रसक्तः स्वयम्भुवा दत्तवरो महात्मा खमास्थितोऽन्तर्हितभीमकायः कथं नु शक्यो युधि नष्ट देहः निहन्तु मध्येन्द्रजिदुध्यतास्त्रः मन्ये स्वयम्भूर्भगवानचिन्त्यः यस्यैतदस्त्रं प्रभवश्च योऽस्य बाणावपातांस्त्वमिहाध्यधीमन् मया सहा व्यग्रमनासहस्व प्रच्छादयत्येष हि राक्षसेन्द्रः सर्वादिशसायकवृष्टिजालैः एतच्च सर्वं प्रतिताग्रशूरं न भ्राजते वानरराजसैन्यम् आवां तु दृष्ट्वा पतितौ विसंज्ञौ निवृत्तयुद्धौ गतरोषहर्षौ ध्रुवं प्रवेक्ष्यत्यमरारिवासम् असौ समादाय रणाग्रलक्ष्मीं ततस्तु ताविन्द्रजिदस्त्रजालैः बभूवधुस्तत्र तथा विशस्तौ स चापितौ तत्र विषादयित्वा ननादहर्षाद्युधिराक्षसेन्द्रः स तत्तदा वानरसैन्यमेवं रामं च सङ्ख्ये सह लक्ष्मणेन विषादयित्वा सहसा विवेश पुरीं दशग्रीवभुजाभिगुप्ता।
इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे इन्द्रजित्माया युद्धं नाम त्रिसप्ततितमः सर्गः।